Namaste devotees. Today it is Soma Pradosha. So I am going to chant a very powerful Pradosha mantra. By listening to this powerful mantra today with devotion for 108 times each in the morning and evening, poverty will be removed, sins will be destroyed, Navagraha doshas will be removed, and Amangala phalas will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namah Shivaya. ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा, दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्। गृहैः प्रपीड्यमानस्य प्रसीद मम शङ्करा। दारिद्र्य प्रार्थये देवं प्रदोषे गिरिजापतिम्।